अथ पञ्चदशोऽध्यायः। वृषराशेः कृत्तिकानक्षत्रस्य चतुर्थचरणम्। शिव उवाच कान्यकुब्जद्विजः कश्चिन् नर्मदा दक्षिणे तटे माहिष्मत्यां वसत्येको द्विजः परमवैष्णवः नामतो योधशर्मेति तस्य भार्या तु दानवी प्रत्यहं वैश्यवृत्तिस्तु विक्रयं चाकरोत् सदा तत्र वैश्य उवासैको धनधान्यसमन्वितः वैश्यतस्तेन विप्रेण स्वर्णं नीतं ऋणं बहु ततो बहुतिथे काले स विप्रो मृत्युमागतः ऋणं तस्मै न दत्तं वै वैश्याय तु स्वकर्मणे मरणे सति विप्रस्तु रौरवं नरकं गतः वैश्यकर्म कृतं तेन स्वकर्म परिमुच्यते 20 वर्षसहस्राणि नागलोके वसत्यसौ नरकान् निःसृतो देवी यातो वृषभशूकरौ योनिद्वयं फलं भुक्त्वा मनुष्यत्वमवाप्तवान् धनधान्यसमायुक्तः तत्पुण्यस्य प्रभावतः ऋणसम्बन्धतो देवी वैश्यः पुत्रत्वमागतः प्रत्यहं तस्य वै द्रव्यं व्ययं कुर्यात् दिने दिने मध्यवेश्या प्रदानेन धनं सर्वं व्ययं कृतम् यदा पुत्रः समुत्पन्नो युवा रूपो भवत्प्रिये तदा मृत्युमवाप्नोति शोकं दत्त्वा तयोस्तदा पुनः पुत्रो न जातो वै पूर्वजन्म विपाकतः प्रायश्चित्तं प्रवक्ष्यामि पूर्वपापविशुद्धये गायत्री लक्षजाप्येन तदर्थं वाटिकापथि कूपं प्रयत्नतः कुर्यात् तडागं विधिपूर्वकं होमं वै कारयेत् चैव विधिपूर्वकं वरानने फलपञ्चं सुवर्णस्य दानं दद्याद् विशेषतः 10 वर्णाः प्रदातव्याः स्वर्णयुक्ता सहाम्बराः भोजयेच्छत विप्रांस्तु यथाशक्ति सदक्षिणान् एवं कृतेन सन्देहो रोगनाशो भवेदनो पुत्रपौत्रा विवर्धन्ते मम वाक्यं न चान्यथा इति 15ोऽध्यायः।